ओ बहुत अस्तु अस्तु। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृष्णं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। इदानीं वयं गतदिवसे प्रमदसम्मदौ हर्षे इति सूत्रपर्यन्तं दृष्टम्। प्रमदसम्मदौ हर्षे इति तावत्पर्यन्तम् अस्माकं ह्यस्तनविषयः आसीत्। ततः वयम् अस्माभिः अग्रे गन्तव्यम्। प्रमदसम्मदौ हर्षे इति अस्ति। तत्र हर्षे इति किं तत् पूर्णविवरणं ह्यः जातम्। अग्रिमं सूत्रं समुदोरजः पशुषु इति अस्ति। समुदोरजः पशुषु इति अग्रिमं सूत्रं। सम च उच्च तत्र समुदोः इति अस्ति। अजः अनन्तरं पशुषु इति त्रिपदं सूत्रम्। सिद्धान्तकौमुद्यां पश्यामः। सिद्धान्तकौमुद्यां अत्र अष्टाध्यायी मध्ये एकक्षणं सूत्रं समुदो रजः पशुषु इति अस्ति। सम उदोः अजः पशुषु इति त्रिपदं सूत्रम्। अप् इति अनुवर्तते। ऋतोरप् सूत्रं तद् इतः पूर्वमपि विषयः समानः एव अग्रे चलति। अप् इति अनुवर्तते। कृत् इति च अन्ये सर्वं प्रत्ययः परश्च आद्युदात्तश्च धातोः भावे अकर्तरि च कारके इत्यादि यथा पूर्वं विवरणानि सन्ति। तत्र समुदोः इति अस्ति। समुदोः इत्युक्ते सम च उच्च तयोः इतरेतर योगद्वन्द्वः समुदौ इति भवति। तयोः इति समुदोः इति तस्य विग्रहवाक्यम्। सम च उच्च तयोः इतरेतर योगद्वन्द्वः समुदौ तयोः इति समुदोः इति। अजः इति तत्र पञ्चमी एकवचनम्। अजः इति पञ्चम्यन्तं पदम्। पशुषु इति सप्तमी बहुवचनम्। पशुविषयकात् इत्यर्थः। पशुसम्बन्धी विषयकात् अर्थात् तत्र जन्तूनां विषये पशुसम्बन्धी विषये भवति इत्यर्थः। तत्र एवमस्ति। तर्हि समुदोः अजः पशुषु इति सूत्रम् अप् कृत् इति अनुवर्तते। सम अनन्तरं समुदोः उपपदयोः अज धातोः पशुविषये धात्वर्थे अप् प्रत्ययः भवति इति अस्ति सूत्रार्थः। सम्पूर्वो अजिः समुदाये उत्पूर्वं च प्रेरणे तस्मात् पशुविषयकात् अप् स्यात् इति सिद्धान्तकौमुदी। अर्थात् एवमस्ति। समुद उपपदयोः अज धातोः पशुविषये धात्वर्थे अप् प्रत्ययः भवति इति तस्य सूत्रस्य अर्थः। किमस्ति? सम्पूर्वक अज समुदाये उत्पूर्वश्च एकं प्रथमं तु सम्पूर्व अज इत्यस्य समुदायार्थे उत्पूर्वश्च अज धातोः प्रेरणे इति तत्र काशिकापेक्षया सिद्धान्तकौमुद्यां किञ्चित् इतोपि विवरणं स्पष्टमस्ति। सम्पूर्वो अजिः समुदायार्थे सम्पूर्वक अजि समुदायार्थे उत्पूर्वं च प्रेरणे उत्पूर्वक अच धातु प्रेरणार्थे अनन्तरं कस्मिन् विषये पशुविषये गम्यमाने पशुसम्बन्धी विषये गम्यमाने इति जन्तूनां विषयः तत्र अस्ति।
पशुविषयकात् अप् स्यात् इति अस्ति। तत्र एवं तत्र सूत्रार्थः भवति। अग्रिमविषयः अस्ति इतोपि किञ्चित् विवरणार्थं, तदा विवरणं करिष्यामि। तर्हि सम्पूर्वः अजिः समुदाये उत्पूर्वं च प्रेरणे तस्मात् पशुविषयकात् अप् स्यात् इति सूत्रार्थः। अर्थः पशुविषयकार्थे गम्यमाने इति अस्ति। सम्पूर्वः अचि इत्यस्मात् समुदायार्थे, उत्पूर्वं च प्रेरणार्थे तत्र अप् प्रत्ययः भवति। अन्येषु अर्थेषु तत्र खञ् प्रत्ययः भवति। एतस्मिन् अर्थे किं भवति? कप् अप् प्रत्ययः भवति। अन्येषु अर्थेषु तत्र खञ् प्रत्ययः भवति इत्यर्थः। तत्र पश्यामः, तत्र अज धातुः अस्ति। तत्र किं पश्यामः वयम्? अज धातु तत्र एकः विषयः अस्ति। आखान्यापूरित्युक्तेः विभावः न इति। तत्र एकः नियमः अस्ति। यदा अजधातोः स्थाने वि आदेशः भवति इति वयम् इतः पूर्वं दृष्टवन्तः। अजेर् व्यखन्यपोः इति सूत्रम्। अजेर् व्यखन्यपोः इति एकं सूत्रमस्ति। तेन सूत्रेण अजधातोः वि आदेशः भवति इति अस्ति। परन्तु तत्र एक व्यावृत्ति अपि अस्ति। खञ् प्रत्यये परे अप् प्रत्यये परे च एतत् न भवति इति अस्ति। अर्थात् निषेधः अस्ति। अजधातोः वि भावः भवति, वि इति आदेशः भवति, परन्तु तत्र व्यावृत्ति अपि अस्ति। खञ् प्रत्यये परे विभावः न भवति, अनन्तरम् अप् प्रत्यये परेपि विभावः न भवति इति अस्ति नियमः। तदेव तत्र अखन्यपूरिति उक्तेः विभावः न इति सूत्रे किं सूत्रम्? अजेर्व्यखान्यपोः इति सूत्रम्। अजेर्व्यखान्यपोः इति सूत्रमस्ति। तस्मिन् सूत्रे अजधातोः विभावः उक्तः, परन्तु तत्र कश्चन निषेधः अपि अस्ति। अजधातोः वि आदेशः भवति, परन्तु कदा न भवति? खञ् प्रत्यये परे अप् प्रत्यये परे च न भवति। अर्थात् खञ् अप् विहाय अन्येषु प्रत्ययेषु परेषु अजधातोः विभावः भवति इति तस्य सूत्रार्थः अस्ति। तर्हि तत्र तेन कारणेन तत्र अखन्यपोः इति उक्तमस्ति इति सूत्रे, तेन कारणेन तत्र किं न भवति? विभावः न भवति। तत्र अज इत्येव भवति, वि इति न भवति। एतस्मिन् विषये वयं बालमनोरमामपि पश्यामः। पश्यतु, समुदोरचः, समुदोः अज इति छेदः, सम उत्तनयोः उपपदयोः इत्यर्थः इति तावदेव अस्ति। अत्र अधिकविवरणं नास्ति। सूत्रे अत्र यद् विवरणम् अस्ति तदेव अस्ति। अत्र एतदस्ति, पश्यन्तु भवन्तः। सम्पूर्वो अजिः समुदाये उत्पूर्वश्च प्रेरणे तस्मात् पशुविषयकात् अप् स्यात्। अखन्यपोः इत्युक्तेः विभावः न इत्यपि अस्ति। तत्र वयं पश्यामः इदानीम् एतदेव अखन्यपोः तत्सूत्रं भवन्तः अनन्तरं द्रष्टुं शक्नुवन्ति। किं सूत्रमस्ति? अजेर्व्यखन्यपोः इति सूत्रं, तस्य उल्लेखः अस्ति एषः अखन्यपोः इति। व्यजेरखन्यपोः इति इत्युक्तेः विभावः न इति तत्र उक्तमस्ति। एतावत्पर्यन्तं तस्य विवरणम् अस्ति। तदनन्तरं तस्य उदाहरणं पश्यामः। समजः इति एकः शब्दः पशूनां संघः इत्यर्थः। पशूनां समूहः, तदर्थं कः शब्दः अस्ति? समजः इति शब्दः। समजः इति शब्दः, समजः इत्युक्ते पशूनां संघः। अनन्तरं तत्र उदजः इति शब्दः अस्ति, तत्र पशूनां प्रेरणम् इत्यर्थः। पशूनां प्रेरणम् इति तस्य अर्थः। इति एवं शब्दद्वयं तत्र अस्ति। समजः अनन्तरं
यदा पशूनां प्रेरणं पशूनां प्रेरयति, यदा कुत्रचित् सर्वान् पशून् स्वीकृत्य नयन्ति तर्हि अग्रे वे शीघ्रं नयतु इत्यादि प्रेरयति इति तदेव उदचः इति शब्दस्य पशूनां प्रेरणम् इत्यर्थः तत्र एवमस्ति। तर्हि अत्र समजः इति शब्दः, अनन्तरं मम भवतां पुरतः एकं निवेदनं, कृपया भवन्तः स्वयं म्यूट् कृत्वा स्थापयन्तु, कारणम् अत्र कोऽपि द्रष्टुं नास्ति, अहम् एतत् सर्वं द्रष्टुं न शक्नोमि। कृपया म्यूट् स्वयं तत्र पश्यन्तु, भवन्तः स्वयं भवतां कम्प्यूटर् म्यूट् अस्ति वा न वा। समजः पशूनां सङ्घः, उदचः पशूनां प्रेरणं। पशुषु किम् इति अस्ति, तत्र समाजो ब्राह्मणानाम् उदाज क्षत्रियाणाम् इति। तत्र एतत् समजः इति शब्दस्य व्युत्पत्ति इति किमस्ति व्युत्पत्ति, तत्र अज् धातुः अस्ति, समजः पशूनाम् इत्यत्र अज् धातु, अज् धातोः अज् धातु इति पूर्वम् आगतं वा इति न जानामि, पश्यामः। अज गतिक्षेपणयोः इति धातु भवन्तः अत्र द्रष्टुं शक्नुवन्ति, पश्यन्तु। अज गतिक्षेपणयोः अजति अजतः अजन्ति इति रूपं भवति। अजसि अजतः अजथ, गत्यर्थे अस्ति अजति इति गच्छति इति, अजति इति अजः, अजः इति अस्ति खलु, अजः। किमर्थम् अजः? अजति इति अजः, अजामि अजावः अजामः इति सिद्धरूपं भवति। तत्र तत्र सम उपसर्गपूर्वक अज् धातु भवति, सम उपसर्गपूर्वक अज् धातु, अनन्तरं कप्पु प्रत्ययः अज्। प्रक्रिया सरला। तर्हि समज इति शब्दः भवति, तस्मात् सुप्रत्यये कृत्य विसर्गे समजः इति रूपं भवति। सम इदानीम् अज, इदानीम् अयम् अर्थः नास्ति इति चिन्तयतु, पशुविषयकः नास्ति, तर्हि खञ्-प्रत्ययः भवति, तत्र खञ्-प्रत्ययः भवति खलु, तत्र कप्पु प्रत्ययः न भवति, खञ्-प्रत्ययः भवति। खञ्-प्रत्ययः भवति चेत् तत्र तद् खञ्-प्रत्ययः भवति चेत् यदा पूर्वं वयं कृतवन्तः तत्र अध उपधायाः इति उपधावृत्तिः भवति। तर्हि किं भवति? समाज इति शब्दः भवति, समाज इति शब्दः भवति, सुप्रत्ययविसर्गे समाजः इति भवति। यदा समूहः इत्येव अर्थः, तत्र समुदायः इत्येव अर्थः, परन्तु समजः इत्युक्ते पशूनां समुदायः, अन्ये मानवानां समुदायः चेत् समाजः इति, ब्राह्मणानां समाजः, वैश्यानां समाजः, बालकानां समाजः इत्यादि इत्यादि प्रयोगाः भवन्ति, तत्र समाजः इति भवति। यदि पशूनां विषयः अस्ति चेत् समजः इति भवति। एवं तत्र द्वयोर्मध्ये भेदः अस्ति, समजः समाजः इति तत्र भेदः भवति। एवमेवं उदजः उदाजः इति भवति। उद भवति चेत् उद अज अनन्तरम् आ भवति चेत् तत्रापि एवमेवम् उदज इति भवति, एवम् उदजः इति रूपं भवति। यदि खञ्-प्रत्ययः भवति चेत् उदाजः इति भवति, उदाजः इति। क्षत्रियाणाम् उदाजः इति अस्ति, क्षत्रियाणाम् उदाजः इति तत्र एकं वाक्यम्। उदाजः क्षत्रियाणां प्रेरणम् इत्यर्थे, क्षत्रियाणां प्रेरणम् इत्यर्थे पश्यतु, अत्र प्रत्युदाहरणानि अपि दत्तानि सन्ति। पश्यतु किम् एवं प्रत्युदाहरणानि, समाजः ब्राह्मणानाम्, उदाजः क्षत्रियाणाम् इति तत्र प्रयोगः। एवं ब्राह्मण, तत्र समाजः इति प्रयोगः खञ्-प्रत्ययान्तः भवति, उदाजः इति खञ्-प्रत्ययान्तः भवति इति तयोर्मध्ये भेदः एवमस्ति। एतावदेव एतस्य सूत्रस्य
विवरणमस्ति। समुदोरजः समुदोरजः पशुषु इति सम्पूर्वो अजिः समुदाये उत्पूर्वश्च प्रेरणे तस्मात् पशुविषयकात् अप् स्यात्। अजघम अघञपोः इत्युक्तेः विभावः न समजः पशूनां संघः उदजः पशूनां प्रेरणं पशूनां किम् इति उदाजः क्षत्रियाणाम् इति अस्ति। एक निमिषद्वयम् अहम् ऑफ करोमि, निमिषद्वयानन्तरम् आगच्छामि। कोऽपि आगतः? तर्हि अत्र किमुक्तम्? अग्रिमं सूत्रं वयं पश्यामः। अक्षेषु ग्लहः इति अग्रिमं सूत्रम्। अक्षेषु ग्लहः इति अस्ति अग्रिमं सूत्रम्। तत्र एवमस्ति पदद्वयं। सूत्रं पश्यामः। अक्षेषु ग्लहः इति अस्ति। ग्लह धातुः अस्ति। अक्षशब्देन देवनं लक्ष्यते। क्रीडा देवनमिति तत्र द्यूतक्रीडा, देवनमिति द्यूतक्रीडा। यथा अक्षक्रीडा इति वदति खलु, तदस्ति द्यूतनं। द्यूतनं नाम द्यूतक्रीडा भवति। तत्र एवमस्ति, द्यूतक्रीडा इति अर्थे गम्यमाने अक्षशब्देन देवनं लक्ष्यते। यत्र यत् पणरूपेण ग्राह्यं तत्र ग्लहः इति निपात्यते इति उक्तम्। अत्र निपातयति, ग्लहः इति शब्दस्य निपातनं करोति। ग्लहः इति निपात्यते। अक्षविषयश्चेत् धात्वर्थो भवति। यदि धात्वर्थः अक्षविषयः अस्ति चेत्, अक्षविषयः इति यदा अक्षक्रीडा द्यूतक्रीडा विषयः अस्ति चेत् इत्यर्थः अत्र दत्तः अस्ति। एतस्य सिद्धान्तकौमुद्यां किञ्चित् इतोपि विवरणं उत्तममस्ति। पश्यतु, किञ्चित् विवरणम् अधिकमस्ति। अक्षशब्देन देवनं लक्ष्यते। अत्र यत् पणरूपेण ग्राह्यं तत्र ग्लहः इति भवति। अक्षक्रीडासम्बन्धे तत्र किमपि व्यवहाररूपेण स्थापयति। यदा भवान् यदि जितः भवति अहं 100 ददामि, अथवा एषः जितः भवति चेत् एतावत् ददामि इति पणनं भवति। तत्र पणनमिति व्यवहारः, आर्थिक द्यूतव्यवहारः। द्यूतक्रीडायां तत् पणः इत्युच्यते। तर्हि यत्र पणरूपेण यद् ग्राह्यं भवति तस्य ग्लहः इत्युच्यते। यदा वयं महाभारतं पश्यामः, तत्र द्यूतक्रीडा अस्ति। तत्र ग्लहः इति सर्वराज्यं सर्वं ग्लहः आसीत्। अन्ततो गत्वा द्रौपदी अपि ग्लहः जातः तत्र। तदेव ग्लहः इत्युक्ते तत्र पणरूपेण यद् ग्राह्यं तद् ग्लहः इत्युच्यते। तर्हि अत्र मूलतः अयं शब्दः कस्मात् निष्पद्यते? ग्रह इति धातोः अयं विषयः भवति। ग्लहः इति निपात्यते। तर्हि अक्षशब्दः देवन द्यूतक्रीडालक्षितः। तत्र शुल्करूपेण यत्किमपि ग्राह्यद्रव्यं भवति तस्मिन् अर्थे विद्यमाने ग्रहधातोः अप् प्रत्ययः भवति। धातोः रेफस्य स्थाने लकारः निपात्यते इति एतावद् विषयः भवति। अर्थात् किं किं भवति? अक्षशब्दः देवनार्थे इत्युक्ते यदा अक्षशब्दः देवनार्थम् अथवा द्यूतक्रीडा अर्थं लक्ष्यते, तत्र द्यूतक्रीडायां शुल्करूपेण यद् ग्राह्यद्रव्यं भवति तस्मिन् अर्थे विद्यमाने ग्रहधातोः अप् प्रत्ययः भवति इति सूत्रार्थः। अनन्तरम् अप् प्रत्ययः अपि भवति। अनन्तरं तत्र किमपि भवति? रेफस्य स्थाने लकारः अपि भवति। तर्हि ग्रह इत्यस्य स्थाने ग्लह इति भवति। निपातनमस्ति, निपातनसूत्रमस्ति यत् अत्र निपात्यते। अत्र ग्लह इति शब्दः निपात्यते। तस्य
पश्यामः वयम् अत्र सिद्धान्तकौमुद्यां पश्यामः। पश्यतु, अक्षशब्देन देवनं लक्ष्यते तत्र यत् पणरूपेण ग्राह्यं तत्र ग्लहः इति निपात्यते इति उक्तम्। अक्षस्य ग्लहः इति उदाहरणं तत्र दत्तमस्ति। अक्षस्य ग्लहः, ग्लहः इति धातोः अर्थः भिन्नः, परन्तु अत्र विशिष्ट अर्थे तस्य प्रयोगः भवति। ग्लह इति धातु नास्ति, ग्रहः इति धातु अस्ति। एवमस्ति, ग्रह उपादाने इति धातु अस्ति। एवमस्ति, गृह्णाति इति ग्रह उपादाने इति धातु अस्ति। तत्र ग्रह धातु अस्ति, गृह्णाति। परन्तु अत्र ग्रहः इति न भवति, ग्लहः इति भवति। अस्मिन् विशेषे अर्थे गम्यमाने ग्लहः इति प्रयोगः भवति। विशेषार्थे गम्यमाने ग्लहः इति तत्र प्रयोगः भवति। तर्हि अत्र अप्पपि निपात्यते, अनन्तरं किं किं निपात्यते? तत्र अप्पपि निपात्यते, रेफस्य लकारः अपि निपात्यते। एवं भवति। ग्रह, ग्रह धातु, ग्रह धातोः तत्र किं भवति? अप् प्रत्ययः निपात्यते, एकः विषयः। अनन्तरं तत्र ग्रह धातोः ग इति तस्य स्थाने एतत् निपात्यते, रेफस्य स्थाने लकारः। तर्हि एवं रूपं भवति, ग्लह इति भवति। तस्मात् सुप्रत्ययरुक्ते विसर्गे ग्लहः इति रूपं भवति। एवं प्रक्रिया भवति, ग्लहः। अन्यत्र यदि अयम् अर्थः नास्ति तर्हि तत्र किं भवति? अयम् अर्थः नास्ति चेत् तत्र ग्रहः इति भवति। तत्र तु ग्रहः इत्येव भवति, तत्र भेदः नास्ति। यथा पादस्य ग्रहः इति तत्र एकं किं वदामि, प्रत्युदाहरणं दत्तमस्ति। पादस्य ग्रहः इति, पादस्य ग्रहः इत्यत्र गृह्णाति इत्यर्थः, पादस्य ग्रहणम् इत्यर्थे तत्र तथा प्रयोगः अस्ति। इति एतयोः द्वयोः मध्ये अर्थभेदः अस्ति। ग्लहः अनन्तरं ग्रहः, एतयोः द्वयोः मध्ये, शब्दयोः मध्ये अर्थभेदः भवति इत्यर्थः। एतत् अस्ति। तदनन्तरं पुनः यदि ग्लहः इति अस्ति, ततोपि वयम् अग्रे गच्छामः इदानीं। तर्हि ग्रह ग्रह अनन्तरं ग्लह ग्लह इति भवति। अग्रे तावदेव तस्मिन् विषये सूत्रे वक्तव्यमस्ति, तावदेव। तत्र एकं प्रयोगं तत्र दर्शयति। किं भवति? व्यात्तुक्षीम् अभिसरणग्लहामदीव्यन् इति एकं काव्यभागः एषः। माघकाव्ये तत्र अस्ति एतत्। तत्र ग्लहाम् इति प्रयोगः दर्शितः अस्ति। तद् दर्शयितुम् अयम् उल्लेखः अत्र कृतः। माघकाव्यस्य एकः श्लोकस्य भागः एषः। व्यात्युक्षीम् अभिसरणग्लहामदीव्यन् इति अस्ति। तत्र ग्लहाम् इति शब्दः तत्र आगतः अस्ति अक्षविषये। तद् दर्शयितुम् अत्र ग्लहाम् इति शब्दः अत्र दर्शयितुं तत्र एतत् दर्शितमस्ति। पुनः अक्षेषु इति तदिदानीं मया उक्तम्। अक्षेषु किम् इति प्रश्नः, अक्षेषु किम् इति प्रश्नस्य उत्तरं, तस्य प्रत्युदाहरणं दत्तम्। अन्येषु अर्थेषु ग्रहः इत्येव भवति, ग्लहः इति न भवति इत्यर्थः। अन्येषु अर्थेषु ग्रहधातुञ्च विशेषगमनं अस्तु। तर्हि वयम् अग्रे गच्छामः। अग्रिमं सूत्रमस्ति प्रजने सर्तेः इति अग्रिमं सूत्रम्। प्रजने सर्तेः इति अग्रिमं सूत्रम्। तत्र एवमस्ति, प्रजने सर्तेः इति द्विपदं सूत्रम्। प्रजने इति सप्तमी एकवचनं, सर्तेः इति पंचमी एकवचनम्।
तत्र प्रजनम् इति शब्दः अत्र किञ्चित् टेक्निकली तत्र आगतः अस्ति। प्रजनम् इति शब्दस्य प्रजनं प्रथमं गर्भग्रहणम् इति तत्र अस्ति। प्रजनं प्रथमं गर्भग्रहणम् इति प्रजनशब्दस्य अयम् अर्थः। तत्र प्रजनं प्रथमं गर्भग्रहणम् इति तत्र सिद्धान्तकौमुद्यामपि अस्ति, काशिकायामपि अस्ति। तत्र सिद्धान्तकौमुद्यामपि प्रजनं प्रजने अर्थे गम्यमाने इति, अर्थात कर्तृभिन्न कारके अनन्तरं भावार्थे प्रजने अर्थे गम्यमाने प्रथम गर्भग्रहणम् इत्यर्थे गम्यमाने तत्र किं भवति? तत्र कः धातुः अस्ति? सृ धातु। सृ धातोः अप् प्रत्ययः भवति इत्यर्थः। अप् प्रत्ययः भवति। प्रजनं प्रथम गर्भग्रहणम् इत्यर्थे सृ धातोः तत्र उपसर्गसहित उपसर्गरहित इति विषयः न आगतः अस्ति। तत्र उपसर्गसहितमेव अत्र उदाहरणं दत्तमस्ति। तर्हि तत्र किं भवति? सृ धातोः अप् प्रत्ययः भवति इति उक्तम्। अप् प्रत्ययः भवति। तर्हि तस्य उदाहरणं पश्यतु। गवाम् उपसरः इति उदाहरणं दत्तमस्ति। खञः अपवादः इति तदस्ति एव। खञः अपवादः। तत्र पशूनाम् उपसरः इति तत्र एवमस्ति। अनन्तरं तत्र अपरमेकम् उदाहरणमस्ति। किं भवति? गवाम् उपसरः इति एकम् उदाहरणम्। अर्थात् गर्भग्रहणम् इति कस्य? गवां धेनूनां प्रथम गर्भग्रहणम् इति अर्थे तत्र गवाम् उपसरः इति प्रयोगः। गवाम् उपसरः उपसरः इति प्रयोगः। उपसरति इति प्रयोगः अस्माभिः पूर्वमपि श्रुतः। कुत्रचित् इतः पूर्वं तद्धितप्रकरणे वा अहम् उक्तवान् अस्मि। उपसरणम् इत्युक्ते गर्भाधानाय पशूनां यदा धेनूनां नयनम् इत्यर्थः। तत्र उपसरणम् इति प्रयोगः अस्ति। यदा तत्र सिद्धान्तकौमुद्यां काशिकायां तस्मिन् विषये पश्यतु। स्त्रीगवीषु पुंगवानां गर्भाधानाय प्रथमम् उपसरणम् उच्यते इति तत्र काशिकायाम् उक्तमस्ति। एवमस्ति तत्र एवं। तर्हि उपसरः इति अस्ति। गवाम् उपसरः इति तत्र एवं सृ धातु अस्ति। सृ धातोः प्रयोगः भवति एकवारं। सरति इति सृ धातु प्रसिद्धमस्ति। सृ धातु सृगतौ इति अस्ति। सरति सरतः सरन्ति इति क्रियापदं तत्र प्रयोगः भवति। तस्य यदा उपसर्गपूर्वक प्रयोगः भवति, उपसर्गः भवति, अनन्तरं सृ इति भवति। एवं ततः अप् प्रत्ययः भवति। तत्र सृ धातोः इदानीम् अ प्रत्ययः भवति। सृ ऋकारान्त अस्ति। सार्वधातुक अर्धधातुकयोः इति सूत्रेण तस्य गुणः भवति। तस्य गुणः भवति चेत् सर् इति भवति। सर् आ इति भवति। मिलित्वा उपसर इति क्रिया भवति। सुप्रत्ययः सुप्रत्ययरुत्ते विसर्गे उपसरः इति रूपं भवति। सार्वधातुक अर्धधातुकयोः इति सूत्रं तत्र विशेषतया स्मर्तव्यमस्ति। तावदेव तत्र उपसरः इति प्रयोगः। अनन्तरं तर्हि तत्र एकः प्रश्नः अस्ति। यदा अयम् एकः शब्दः अस्ति, अवसरः इति शब्दः अस्ति, तर्हि कथम् अवसरः इत्यस्य कः अर्थः? अवसरः इत्यस्य एतदस्ति खलु, तस्य कथम् अवसरः प्रसरः इति प्रश्नः। तत्र तु अयम् अर्थः तु नास्ति एव। कः अर्थः? उपसरणार्थः प्रथमगर्भग्रहणम् इत्यर्थः तु नास्ति एव।
अवसरः इत्यत्र प्रसरः इत्यत्र तर्हि तत्र कथं प्रयोगः कथं तत्र निष्पत्तिः इति प्रश्नः तदेव कथम् अवसरः पश्यतु कथम् अवसरः प्रसरः इति प्रश्नः कथम् अवसरः तत्र अस्ति बालमनोरमायां किमपि अस्ति वा इति पश्यन् अस्मि तत्र पश्यतु कथमिति उपसरणं प्रसरणम् इत्यर्थे प्रजनाप्रतीतेः अपभावात् खनि उपदा वृद्धिः स्यादिति आक्षेपः समाधत्ते तत्र प्रश्नः एषः यदा सृ धातु प्रथमगर्भग्रहणम् इत्यर्थे अप् प्रत्ययः भवति इति उक्तं तर्हि अन्यत्र किं भवितुमर्हति अन्येषु अर्थेषु खञ्जप्रत्ययः भवितुमर्हति कारणम् अयं सर्वं खञ्जः अपवादः खञ्जप्रत्ययस्य अपवादः एषः तर्हि खञ्जप्रत्ययः यदि अप् प्रत्ययः अस्मिन् अर्थे भवति पूर्वमुक्तं प्रजने इति उक्तं प्रजने अप् प्रत्ययः भवति प्रजने अर्थे गम्यमाने यदि प्रजनार्थः नास्ति चेत् खञ्जप्रत्ययः भवति खञ्जप्रत्ययः भवति चेत् अवसारः इति रूपं भवति खञ्जप्रत्ययः भवति चेत् अवसारः प्रसारः इत्यादि रूपाणि भवन्ति परन्तु अत्र तु तथा न दृश्यते अत्र तु अवसरः इति प्रसरः इति दृश्यते तर्हि कथं रूपम् इति प्रश्नः इदानीं विषयः ज्ञातः इति मन्ये तर्हि अवसरः प्रसरः इति रूपं कथं भवति इति प्रश्नः कथम अवसरः प्रसरः कारणम् अप् प्रत्ययस्य नियमः कृतः अप् प्रत्ययः कस्मिन् अर्थे भवति प्रजनार्थे भवति अन्येषु अर्थेषु अप् प्रत्ययस्य अप् प्रत्ययः भवति इति अत्र उल्लेखः नास्ति तर्हि तस्य आशयः कः खञ्जप्रत्ययः भवति खञ्जप्रत्ययः भवति चेत् अवसरः इति रूपं न भवति तत्र वृद्धिः भवति अवसारः इति रूपं भवति प्रसारः इति रूपं भवति अचोनिति इति भवति परन्तु तथा नास्ति अवसरः प्रसरः इत्येव दृश्यते तर्हि तत् कथम् इति प्रश्नः अस्य उत्तरम् उक्तम् अधिकरणे पुंसि संज्ञायां तत्र खः तत्र विवरणं तत्र अर्थः भिन्नः तत्र अर्थः भिन्नः तत्र पुंसि अधिकरणार्थे अस्ति अयं विषयः अधिकरणार्थे तत्र विषयः अस्ति अधिकरणार्थे सूत्रमस्ति पुंसि संज्ञायाम् इति तत्र सूत्रं दत्तमस्ति तत्र खप् प्रत्ययः विधीयते खप् प्रत्ययविधायकं सूत्रम् पुंसि संज्ञायां खः प्रायेण इति सूत्रमस्ति पुंसि संज्ञायां खः प्रायेण इति करणार्थे अधिकरणार्थे च तत्र किं भवति खप् प्रत्ययः विधीयते खप् प्रत्ययः विधीयते तत्र खप् प्रत्ययः विधीयते चेत् तत्र एवं तत्र भवति अधिकरणार्थे इति कथं कथम् अर्थः भवति इति पश्यतु भवन्तः अत्र उपसरति अस्मिन् प्रसरति अस्मिन् इति अधिकरणकारके काले अर्थे पुंसि संज्ञाया खप् प्रायेण इति खप् प्रत्ययः अत्र उपसरः इति अवसरति इति चिन्तयतु उपसरति अस्मिन् न अपसरति अस्मिन् प्रसरति अस्मिन् इति अधिकरणकारके काले अर्थे पुंसि संज्ञायां खः प्रायेण इति सूत्रेण तत्र खप् प्रत्ययः भवति खप् प्रत्ययः तस्य माइक ऑन अस्ति कृपया माइक ऑफ करोतु
अस्तु तर्हि तत्र अवसरति अस्मिन् इति प्रसरति अस्मिन् इति च अधिकरणकारके काले अर्थे तत्र पुंसि संज्ञायां खः प्रायेण इति खप् प्रत्ययः अस्ति। अत्र अप् प्रत्ययः अपि नास्ति, खञ् प्रत्ययः अपि नास्ति। अत्र विषयः अस्ति खप् प्रत्ययः भवति। खप् प्रत्ययः भवति चेत् तत्र एवं तत्र सिद्धं तत्र रूपं भवति अवसरः इत्यत्र। कथं भवति अत्र अव इति अस्ति, अव अनन्तरं सृ धातुः अस्ति, सृ धातोः पुनः अयं प्रत्ययः भवति, एवं भवति। तर्हि आव अनन्तरं सृ अनन्तरम् आ इति भवति। आव अनन्तरं सरे इति भवति खलु, सरे अनन्तरम् आ, एवं आव सर इति रूपं भवति। तत्र खञ् प्रत्ययः नास्ति इति वाक्यः। अवसरः इति रूपं भवति। एवमेव प्रसरः इत्यपि रूपं भवति। अवसरः इत्यपि रूपं भवति, प्रसरः इत्यपि रूपं भवति। अत्र उभयत्रापि खञ् प्रत्ययः नास्ति, खप् प्रत्ययः अस्ति इत्यर्थः। खप् प्रत्ययः इति एतस्य विषयस्य विवरणम् अस्ति। एतावदेव तत्र तस्मिन् विषये विवरणं दत्तमस्ति। अत्र अस्य सूत्रस्य विषये एतावदेव विवरणम् अस्ति। अधिकरणे पुंसि संज्ञायाम् इति खप् प्रत्ययः इति एतत् सूत्रम् अत्र समाप्तं। पुनरेकवारं पश्यामः। प्रजने सर्तेः प्रजनं प्रथमगर्भग्रहणं गवाम् उपसरः कथम् अवसरः प्रसरः इति अधिकरणे पुंसि संज्ञायाम् इति खप् प्रत्ययः भवति इति तस्य अर्थः। एतावत् उक्त्वा पुनः अग्रे गच्छामः। अग्रिमं सूत्रमस्ति ह्वः सम्प्रसारणं च न्यभ्युपविषु इति अस्ति। न्यभ्युपविषु इति अस्ति। न्यभ्युपविषु इत्युक्ते तत्र उपसर्गचतुष्टयमस्ति। नि अभि अनन्तरम् उप अनन्तरं वि इति न्यभ्युपविषु। निश्च अभिश्च उपश्च विश्च इति तत्र इतरेतरयोगद्वन्द्वः न्यभ्युपवयः तेषु इत्यर्थे न्यभूपविषु इति न्यभ्युपविषु न्यभ्युपविषु इति सप्तमी बहुवचनं। तत्र नि अभि उप वि एतेषु उपपदेषु तत्र किं भवति, तत्र अप् प्रत्ययः विधीयते। कः धातुः अस्ति, ह्वः इति ह्वेञ् धातुः अस्ति। अत्र पश्यतु, ह्वः सम्प्रसारणं च, ह्वः इति पञ्चमी एकवचनं, ह्वेञ् धातोः इत्यर्थः, सम्प्रसारणं च, सम्प्रसारणमपि भवति, तद् दर्शयामि। नि अभि उप वि षु इति तत्र अस्ति। षु इति सप्तमी बहुवचनस्य प्रत्ययः। नि अभि उप वि इत्येतेषु उपपदेषु ह्वेञ् धातोः अप् प्रत्ययः, अप् प्रत्ययस्य अनुवृत्तिः अस्ति, अप् प्रत्ययः भवति। अनन्तरं सम्प्रसारणं च भवति, ह्व इत्यस्य सम्प्रसारणं भवति इत्यर्थः। सम्प्रसारणमपि भवति। सूत्रार्थं पश्यतु। अत्र नि अभि उप वि इत्येतेषु उपपदेषु ह्वयतेः धातोः सम्प्रसारणम् अप् प्रत्ययः च। नि अभि उप वि इत्येतेषु उपपदेषु ह्वयतेः धातोः सम्प्रसारणम् अप् प्रत्ययः च। खञः अपवादः इति उक्तं। खञ् प्रत्ययस्य अपवादः अस्ति एषः। सिद्धान्तकौमुद्यां विशेषतया अर्थः दत्तः नास्ति। अत्र पश्यामः। पश्यतु, नि
अभि उप वि येषु चतुर्षु उपपदेषु ह्वयतेः अप् स्यात् संप्रसारणं च इति खञ्जः अपवादः इति बालमनोरमा। बालमनोरमायाम् एवमस्ति नि अभि उप वि येषु चतुर्षु उपपदेषु ह्वयतेः अप् स्यात् संप्रसारणं च इति तत्र एतस्य सूत्रस्य विवरणं बालमनोरमायां दत्तमस्ति। एतावदस्ति तस्य विवरणमस्ति। इदानीं प्रक्रियां पश्यामः। प्रक्रियायां किं किं रूपमस्ति? निहावाः, अभिहावाः, उपहावाः, विहावाः इति अस्ति। एतेषु चतुर्षु उपपदेषु एवं भवति। खेञ् धातुः अस्ति। धातुं पश्यतु। क्वेञ् धातुः अस्ति स्पर्धायाम् इति अस्ति। एकवारं पश्यामः। एकक्षणम्। क्वेञ् स्पर्धायां शब्दे च इति तत्र पश्यतु। ह्वयति, ह्वयति, ह्वयतः, ह्वयन्ति उभयपदी अस्ति भ्वादिगणे। ह्वयते इत्यपि रूपमस्ति, ह्वयति इत्यपि रूपमस्ति, ह्वयते इत्यपि रूपमस्ति उभयपदी। तत्र एतदस्ति धातु। इदानीं प्रक्रियां पश्यामः। ह्वे इति भवति, कथं भवति इति पश्यामः। प्रथमम् उदाहरणं तत्र अस्ति निहावाः इति अस्ति। नि इति उपसर्गः, ह्वे इति धातु, अनन्तरम् अप् प्रत्ययः। एतेन सह एतेन सूत्रेण भवति ह्वः सम्प्रसारणं च न्यभ्युपविषु इति सूत्रेण तत्र अप्रत्ययः कप् अप् प्रत्ययः भवति। इदानीं किं भवति इति उक्तं तत्र एतस्य ह्वे इत्यस्य किं भवति? सम्प्रसारणं भवति इति। तत्र आदेश ह्वेञ् अस्ति, तत्र आदेश उपदेशे अस्ति, तत्र आकारादेशः भवति, अकारादेशः भवति, आदेश उपदेशे अस्ति इति आकारः भवति। आकारः भवति चेत् तत्र आदेशो भवन्तः जानन्ति, एतत् अहं बहुवारं पूर्वमपि उक्तवान्। यदा एकारान्तधातुः भवति चेत् आदेशः भवति, तर्हि तत्र वा इति भवति, आदेश उपदेशे अशिति इति सूत्रं। तत्र तेन सूत्रेण एकारस्य स्थाने आकारादेशः भवति। नि ह्वा अ इति भवति, ह्वा अ इति भवति। इदानीम् अत्र नि सम्प्रसारणं भवति। सम्प्रसारणं भवति चेत् वकारस्य स्थाने उकारः भवति। सम्प्रसारणं इको एणजि इत्यस्य विपरीतं भवति। इको एणजि स्थाने उ स्थाने वा भवति, अत्र वा स्थाने उ भवति। तत्र ह इति भवति, वकारस्य स्थाने उकारः भवति, तदनन्तरम् आ इति दीर्घः अस्ति, पुनः प्रत्ययः का इति भवति। एवमस्ति। नि ह उ आ अ इति भवति। उकारः नाम वकारस्य सम्प्रसारणे उकारः। तदनन्तरं यः आकारः अस्ति सः आकारः अपि एवमेवं भवति। सम्प्रसारणं भवति चेत् सम्प्रसारणाच्च इति सूत्रमस्ति। सम्प्रसारणाच्च इति सूत्रेण तत्र किं भवति? उ अनन्तरम् आ, एतयोः द्वयोः मध्ये पूर्वरूप एकादेशः भवति। सम्प्रसारणाच्च इति उकार अकारयोर्मध्ये पूर्वरूप एकादेशः। पूर्वरूपं नाम उकारः भवति, एकादेशः भवति। तर्हि नि ह द्वयोर्मध्ये पूर्वरूपः भवति। उ अनन्तरं तत्र उकार आकारयोः पूर्व नि हु आ इति भवति। नि हु आ इति भवति चेत् तत्र सार्वधातुकार्धधातुकयोः इति सूत्रेण तत्र उकारस्य गुणः भवति। उकारस्य गुणः भवति चेत् नि हो आ इति भवति।
अवादेशः नि ह व इति भवति। तस्मात् सुप्रत्यये विसर्गे निहावाः इति शब्दस्य व्युत्पत्तिः निहावाः इति भवति। तस्य यदा नि इत्यस्य स्थाने यदि तत्र अभि इति करोति चेत् अभिहावा इति रूपं भवति, अथवा तस्य स्थाने पुनः उप इति करोति चेत् उपहावा इति भवति, तस्य पुनः वि इति करोति चेत् विहावा भवति। तत् भवन्तः एवमेवं नि इत्यस्य स्थाने अभिहावा भवति अथवा उपहावा भवति अथवा विहावा भवति इति अस्माभिः अवगन्तव्यम् इत्यर्थः। तत्र अन्य उदाहरणानि एवमेवं द्रष्टव्यानि। निहावाः निहावाः अभिहावाः उपहावाः विहावाः इति। एतान् विहाय अन्य यदि उपसर्गः भवति चेत् तत्र तु भिन्नं रूपं भवति, तत्र खञ् प्रत्ययः भवति। येषु किं विह्वा प्रह्वायः इति रूपं तत्र प्रत्युदाहरणं दत्तमस्ति। तत्र प्रह्वायः इति रूपं भवति। प्रह्वे भवति आह्वायः प्रह्वायः इत्यादि रूपाणि भवन्ति। तत्र सम्प्रसारणं न भवति। तत्र पूर्वं यदा उक्तं तत्र प्रह्वा अनन्तरं तत्र कथं भवति इति वदामि। तत्र प्रह्वायः इति भवति, अन्य उपसर्गः भवति चेत् प्रह्वायः इति भवति। तस्य किञ्चित् प्रक्रियायां भेदः अस्ति, दर्शयामि। प्र इति भवति आदेश उपदेशे भवति, तेन कारणेन एवमेवं धातु भवति इति भवति। तत्र नेपुवेषु इति भवति। तत्र अयं तत्र खञ् प्रत्ययः अप् प्रत्ययः एव भवति, अप् प्रत्ययः भवति अत्र, परन्तु तत्र विशेषः नाम अप् प्रत्ययः भवति, परन्तु सम्प्रसारणं न भवति। अत्र सम्प्रसारणं न भवति। तर्हि प्र ख्वा अ इति भवति। तत्र एकं नियमः अस्ति, आकारान्त धातु भवति चेत् युक् आगमः भवति। आतो युक् चिन् कृतोः इति सूत्रम्। आतो युक् चिन् कृतोः इति सूत्रमस्ति। तेन सूत्रेण प्रा ख्वा अत्र एक आगमः भवति, युक् आगमः भवति। युक् आगमः भवति चेत् एवम् आतो युक् चिन् कृतोः इति सूत्रं पूर्वम् आगतमस्ति। इतः पूर्वमपि अस्माभिः दृष्टं तत् सूत्रम्। तर्हि भवन्तः अनन्तरं द्रष्टुं शक्नुवन्ति, नवीनाः सन्ति। आतो युक् चिन् कृतोः इति सूत्रं। तर्हि वा तत्र युक् इत्यत्र उकयोः लोपः भवति, उ अनन्तरं क लोपः भवति। तर्हि य इति अवशिष्येत। तत्र य इति तत्र भवति, य अनन्तरम् आ भवति, मिलित्वा किं भवति, प्र ख्वा य प्रह्वाय इति भवति। अत्र एवं भवति, प्रह्वाय इति प्रातिपदिकं भवति। तस्मात् सुप्रत्यये विसर्गे प्रह्वायः इति प्रक्रिया भवति। एवम् अन्य उपसर्गाः भवन्ति चेत् ख्वा धातोः ह्वे धातोः यदि अन्य उपसर्गाः भवन्ति चेत् तत्र सम्प्रसारणं न भवति। अपप्रत्ययः तु भवत्येव, परन्तु सम्प्रसारणं न भवति इत्यर्थः। तस्य आशयः एवमस्ति। एतदस्ति तस्य प्रह्वायः इति भवति। तदेव येषु किम् इति उत्तरं प्रह्वायः इति अस्ति। आङ्गियुद्धे इति अग्रिमं सूत्रम्। आङ्गियुद्धे इति अस्ति। आहूयन्ते अस्मिन् इति आहवः। आहवः इत्युक्ते युद्धम्, युद्धम् इत्यर्थः। आहवः किमर्थम्?
अत्र आहूयन्ते अस्मिन्, आहूयन्ते अस्मिन् इत्यर्थे आहवः इति शब्दः भवति। अर्थात यदा तत्र लल्कारना इति हिंदी भाषायां वदति, यदा यदा एवं युद्धार्थम् आह्वयति तत्र तत्र तदर्थे आह्वयन्ति, आहूयन्ते अस्मिन् इत्यर्थे आहवः आङि युद्धे इति अस्ति। भावार्थे आङ् उपसर्गपूर्वक हेञ् धातु, आङ् उपसर्गपूर्वक ह्वेञ् धातु। आङि युद्धे, आङ् उपसर्गपूर्वक सप्तमी एकवचनम्, इद्यपि सप्तमी एकवचनं, क्वः इति अत्र अनुवर्तते, सम्प्रसारणम् इति अनुवर्तते, अप् इति अनुवर्तते, कृत् इति अनुवर्तते। एतेषां सर्वेषां तत्र अनुवृत्तिः अस्ति। क्वः इति अनुवर्तते, सम्प्रसारणम् इति अनुवर्तते, अप् अनन्तरं कृत्, प्रत्ययः परश्च आद्युदात्तश्च अनन्तरं धातोः इत्यादि तत्र तत्र अधिकाराः भवन्ति। आङि उपपदे ह्वयतेः धातोः सम्प्रसारणम् अप् प्रत्ययश्च भवति युद्धे अभिधेये। यथा युद्धार्थः विवक्षितः भवति, युद्धार्थे विवक्षिते तत्र किं भवति, आङि उपपदे ह्वयतेः धातोः सम्प्रसारणं भवति इत्यर्थः, युद्धे अभिधेये। आहूयन्ते अस्मिन् इति आहवः, आहूयन्ते अस्मिन् इति आहवः। तत्र आहवः इति शब्दः आहूयन्ते अस्मिन् इत्यर्थे। आङि उपपदे ह्वयतेः अप् सम्प्रसारणं च युद्धे वाच्ये इति बालमनोरमा। सिद्धान्तकौमुद्यां किमपि नास्ति, केवलम् आहूयन्ते अस्मिन् इति आहवः इति पदव्युत्पत्तिं दर्शितवान्, पदस्य अर्थं दर्शितवन्तः। तत्र सूत्रार्थः बालमनोरमायां दत्तमस्ति, आङि उपपदे ह्वयतेः अप् सम्प्रसारणं च युद्धे वाच्ये इत्यर्थः। तत्र आङि युद्धे तत्र पश्यतु, तत्रापि प्रक्रिया समाना अस्ति, विशेषतः किमपि नास्ति, यदा वयं पूर्वं कृतवन्तः तदेव अस्ति। तत्र सम्प्रसारणम् एतत् सर्वं भवति, आ उपसर्गः भवति इत्येव अस्ति भेदः, अन्यत् किमपि नास्ति। आ भवति, आदेश उपदेशे अस्ति, ह्वा भवति, अप् प्रत्ययः भवति, तावदेव। आ अनन्तरं ह अनन्तरं उ सम्प्रसारणम् अनन्तरं आ अनन्तरं आ। तत्र आ उ आ सम्प्रसारणाच्च इति पूर्वरूपे एकादेशः। आ हो आ अवादेशः, आ अव अनन्तरं आ सूत्ररूपम् अभवत्, आ आव इति शब्दः भवति, तत्र आहवः इति भवति। यदि सः अर्थः नास्ति तर्हि आह्वायः इति भवति, तत्र सम्प्रसारणं न भवति इति भेदः। अन्यथा तु किं भवति, आह्वायः इति भवति, आह्वायः आह्वायः इति भवति, तत्र सुप्रत्ययः इति भेदः एतयोः द्वयोः मध्ये। आहवः एतत् आहवः इति जातम्, आहवः इति रूपं। यदि युद्धार्थम् आह्वयन्ति, आहूयन्ते अस्मिन् इति आहवः, यदि तथार्थः नास्ति चेत् आह्वायः, आह्वायः इति रूपद्वयं तत्र भवति। एतेन सह वयम् अत्र समापयामः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामये, सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति।